ॐकुज अष्टोत्तरशतनामावली ॐ महीसुताय नमः वों महाभागाय नमः वों मंगलाय नमः वों मङ्गलप्रदाय नमः महावीराय नमः वो महासूराय नमः वों महाबलपराक्रमाय नमः वों महारौद्राय नमः वों महाभद्राय नमः वों माननीयाय नमः वों दयाकराय नमः ॐ मानदाय नमः ॐ अमर्षणाय नमः ॐ क्रूराय नमः ॐ तापपापविवर्जिताय नमः ॐ सुप्रतीपाय नमः वों सुताम्राक्षाय नमः ॐ सुब्रह्मण्याय नमः ॐ सुखप्रदाय नमः ॐ वक्राय नमः वं स्तम्भादिगमनाय नमः ॐ वरेण्याय नमः ॐ वरदाय नमः ॐ सुखिने नमः ॐ वीरभद्राय नमः ॐ विरूपाक्षाय नमः वों विदुरस्ताय नमः वों विभावसवे नमः वों नक्षत्रचक्रसञ्चारिणे नमः वो क्षत्रपाय नमः वों क्षत्रवर्जिताय नमः वों क्षयवृद्धिविनिर्मुक्ताय नमः वों क्षमायुक्ताय नमः ॐ विचक्षणाय नमः वों अक्षीणफलदाय नमः ॐ चक्षुर्गोचराय नमः ॐ सुबलक्षणाय नमः ॐ वीतरागाय नमः ॐ वीतभयाय नमः ॐ विद्वराय नमः ॐ विश्वकारणाय नमः वों नक्षत्रराशिसञ्चाराय नमः ॐ नानाभयनिकृन्तनाय नमः ॐ कमनीयाय नमः ॐ दयासाराय नमः ॐ कनक्कनकभूषणाय नमः ॐ भयज्ञाय नमः वों भव्यफलदाय नमः वों भक्ताभयवरप्रदाय नमः वो शत्रुहन्त्रे नमः वो श्यमोपेताय नमः वों शरणागतपोषणाय नमः वों साहसाय नमः वों सद्गुणाय नमः वों अध्यक्षाय नमः ॐ साधवे नमः ॐ समरदुज्जयाय नमः ॐ दुष्टदूराय नमः ॐ शिष्टपूज्याय नमः ॐ सर्वकष्टनिवारकाय नमः ॐ दुश्चेष्टवारकाय नमः ॐ दुःखभञ्जनाय नमः ॐ दुर्धराय नमः ॐ हरये नमः ॐ दुःस्वप्नहन्त्रे नमः ॐ दुर्दर्शाय नमः ॐ दुष्टगर्वविमोचनाय नमः ॐ भरद्वाजकुलोद्भूताय नमः ॐ भूषुताय नमः ॐ भव्यभूषणाय नमः ॐ रक्ताम्बराय नमः ं रक्तवपुषे नमः भक्तपालन तत्पराय नमः वों चतुर्भुजाय नमः वों गदादारिणे नमः वो मेषवाहाय नमः वों अमितासनाय नमः वों शक्तिशूलधराय नमः वों शक्ताय नमः ॐ शस्त्रविद्याविशारदाय नमः ॐ तार्किकाय नमः ॐ तामसादाराय नमः ॐ तपस्विने नमः ॐ ताम्रलोचनाय नमः ॐ तप्तकाञ्चनसङ्कासाय नमः ॐ रक्तकिञ्जल्कसन्निभाय नमः ं गोत्रादिदेवाय नमः वों गोमजचराय नमः वो असृजे नमः वों मङ्गारकाय नमः ॐ अवन्तिदेशाधीशाय नमः वों जनार्दनाय नमः वों सूर्ययाम्यप्रदेशस्थाय नमः वों यौवनाय नमः ॐ त्रिकोणमण्डलगताय नमः वों याम्यदिक्मुखाय नमः ॐशाधिपत्सन्नुताय नमः ॐ सुचये नमः ॐ सुचिकराय नमः ॐ सूराय नमः ॐ सुचिवस्याय नमः ॐ सुभावहाय नमः ॐ मेषवृश्चिकराशिये नमः ॐ मेधाविने नमः ॐ मितभाषणाय नमः ॐ सुखप्रदाय नमः ॐ सुरूपाक्षाय नमः ॐ सर्वाभीष्टफलप्रदाय नमः ॐ श्रीमते अङ्गारकाय नमः